सुप्रभातं प्रिय छात्राः। पश्यतु अत्र चित्रमस्ति। किमस्ति? चित्रमस्ति। तर्हि कः अस्ति? रामः अस्ति। रावणः अस्ति। रामः रावणं हतवान्। रामः रावणं हतवान्। रावणं कः हतवान्? रामः। अत्र हतवान् क्रियापदमस्ति। किमस्ति? क्रियापदमस्ति। रामः कर्तरिपदमस्ति। रामः किमस्ति? कर्तरिपदमस्ति। क्रिया संपादनं ये कुर्वन्ति ते कथ्यन्ते कारकम्। किं कथ्यन्ते? कारकम्। अद्य वयं किं पठिष्यामः? कारकम्। तर्हि कारकं किम्? अत्र पश्यतु क्रियाजनकत्वं कारकत्वं। क्रियाजनकत्वं कारकत्वं। ये क्रिया संपादनं कुर्वन्ति ते अपि कारकं कथ्यन्ते। अपि च तर्हि कारकं यथा रामः रावणं हतवान्, तर्हि अत्र रामः कारकः अस्ति। किमस्ति? कारकः अस्ति। विषयमस्ति कारकानि कति सन्ति? कारक कितने होते? संस्कृत भाषायां कारकानि कति भवन्ति? षड् भवन्ति। तर्हि नामानि किम्? एवं पश्यतु कर्ता कर्म च करणं। कर्ता कर्म च करणं। संप्रदानं तथैव च। संप्रदानं तथैव च। उपादानम् अधिकरणं च। उपादानम् अधिकरणं च। इत्याहुः कारकानि षट्। इत्याहुः कारकानि षट्। संस्कृते कारकानि षट्। कर्ता कर्म करण संप्रदान उपादान अधिकरणं। संबंध संबोधनं च संस्कृते कारकानि नास्ति। संबंध तत्र क्रियापदं नास्ति। तत्रैव संबोधन संबंध कारक संस्कृते न भवति। अपि च कर्ता जः कार्यं करोति। जः कार्यं करोति। स कर्ता। रामः रावणं हतवान्, तर्हि रामः कः कर्ता? कर्ता अस्ति। रामः कर्ता अस्ति। तत्पश्चात् पश्यतु कर्मकारक। कर्मकारक जेन क्रिया प्रभावं भवति, जिसके द्वारा क्रिया भवति। रामः रावणं हतवान्। अत्र रावणं किमस्ति? कर्मकारक। कः हतवान्? रामः। कं हतवान्? रावणम्। अत्र रावणं किमस्ति? कर्मकारक। कर्मकारक किमस्ति? जेन साधन द्वारा बोध्यते तर्हि कर्मकारक। आचार्य कलमेन लिखति। आचार्य केन लिखति? कलमेन। अत्र कलमेन कः कारक? कर्मकारक। अत्र पदो रामः लेखन्या लिखति। रामः लेखन्या लिखति। तर्हि अत्र लेखन्या कस्मिन् कारके अस्ति? कर्मकारके अस्ति। संप्रदानकारकं किं? यः कोऽपि ददाति वा किञ्चित् अपि कार्यं करोति तर्हि संप्रदानकारकं। संप्रदानार्थे चतुर्थी विभक्ति भवति वा? रामः मोहनाय पुस्तकं ददाति। रामः मोहनाय पुस्तकं ददाति। कस्मिन् पुस्तकं ददाति? मोहनाय। अस्मिन् वाक्ये मोहनाय कस्मिन् कारके अस्ति? संप्रदानकारके। तर्हि तत्पश्चात् अपादानकारक। यदा अलगा पृथक् भवति एतादृशं भवति तर्हि अपादानकारक। अपादान वृक्षात् पर्णं पतति। वृक्षात् पर्णं पतति पृथक् भवति तर्हि वृक्षात् कस्मिन् कारके अस्ति? अपादानकारके अस्ति। अपि च अधिकरणकारकं। यत्र क्रियाया कार्यं भवति, आधारः भवति, क्रियाया आधारः यत्र भवति तर्हि अधिकरणकारकं। यथा गृहे बालकः अस्ति। बालकः कुत्र अस्ति? गृहे। तर्हि गृहे किमस्ति? अधिकरणकारकम्। अपि च पश्यतु कर्ता कारके का विभक्ति भवति? प्रथमा विभक्ति। कर्मकारक द्वितीया विभक्ति। कर्मकारक तृतीया विभक्ति। संप्रदानकारक चतुर्थी विभक्ति। उपादानकारक पंचमी विभक्ति। अधिकरणकारक सप्तमी विभक्ति। सप्तमी विभक्ति। तत्पश्चात् पश्यतु
शब्दरूपम किमस्ति शब्दरूपम् शब्दरूपस्य प्रयोगः कारक एव भवति अवगतम् तर्हि एतादृशं स्मरणं कीदृशं भवति गीतमाध्यमेन कीदृशं भवति गीतमाध्यमेन तर्हि पश्यतु देवः देवो देवाः देवः देवो देवाः देवं देवो देवान् देवान् देवं देवो देवान् देवान् देवेन देवाभ्यां देवः देवाय देवाभ्यां देवेभ्यः देवेभ्यः देवात् देवाभ्यां देवेभ्यः देवस्य देवयोः देवानां देवानां देवे देवयोः देवेषु हे देव हे देवो हे देवा हे देवा पुनः एक दुई एतादृशं देव शब्दरूप वयं सर्वे स्मरामः गृहकार्यं किं भवति देव शब्दरूप स्मरत् किं भविष्यति तत्पश्चात् पश्यतु एतादृशम् अस्ति यदि रावणं बाणेन हतवान् किमस्ति रामः रावणं अत्र वानेन कस्मिन् विभक्तो अस्ति कस्मिन् विभक्तो अस्ति रामः सीतायै रावणं हतवान् सीतायै कस्मिन् विभक्तो अस्ति चतुर्थी विभक्ति सीतायै लतायै चतुर्थी विभक्ति रामः वनात् गत्वा वन से जाकर रामः वनात् गत्वा रावणं हतवान् वनात् वृक्षात् यदा पंचमी विभक्ति भवति तर्हि का कारक रामः वनात् लङ्कायां गत्वा कुत्र गत्वा लङ्कायां गत्वा रावणं हतवान् तर्हि लङ्कायाम् अत्र का विभक्ति अस्ति सप्तमी विभक्ति सप्तमी विभक्ति यदा भवति तर्हि अधिकरणे सप्तमी वदतु कर्मणि प्रथमा कर्मणि द्वितीया कर्णे तृतीया संप्रदाने चतुर्थी अपादाने पंचमी संबंधे षष्ठी अधिकरणे सप्तमी संबोधने प्रथमा च एतादृशं वयं सर्वे अद्य किं अपठम्
अद्य वयं सर्वे कारकप्रकरणम् अपठम् अपि च कारकस्य परिभाषा कारकस्य कति भेदा संस्कृते कति भेदा भेदा कारकस्य भेदा उदाहरण सहित अपि च कीदृशं वयं सर्वे शब्दरूपाणि स्मरामः कीदृशं स्मरामः शब्दरूपाणि